श्री विद्यां परिपूर्णमेरु शिखरे अप्यायस्व समेत ते विश्वतः सोम वृष्ण्यं भवावाजस्य संगते अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निञ्च विश्वशम्भो मापश्च विश्वभेषजी गौरी विमाय सल्लान् तक्षत्येकपति द्विपति शाचतुष्पति अष्टापति नवपति बभूषि सहस्राक्षरा परमे व्योमन् देवता प्रत्यदेवता सहित मूर्धा देव ककुत्पति पृथिव्या अपागुम्रेता गुंसिजिन्वति स्योना पृथिवीभवानि वृक्षराणि वेशनि यच्छान्न शर्म सप्रताः क्षेत्रस्य पत्ना वै गुंहितेनेव जयामसि गामश्वं पोषयत् न वासनो मृडाति दृशे दस्वाग्ने प्रजया गृह्येन मिष्टा पूर्ते सगुं श्रूयेथामेन च पुनः कृण्वगुस्त्वा पितरं युवानमन्वातागुंसि त्वैतन्तुमेतम् इदं विष्णुर्विचक्रमेते यथा निदे पदं सम्मूढमस्य पागुं सुरे सहस्रशीर्षा पुरुषः सहस्राक्षसस्पत् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् शान्तिरस्तु यदर्यो हरः आद्युमद्विपातिकृतमज्जनेषु यच्छवसर्त प्रजातस्मात् द्रविणं देहि चित्रं ब्रह्मजज्ञानं प्रथमं पुरस्त्वात् द्विसीमतः सुर्चो वेनावः स बुद्ध्या उपमा अस्य विष्टातस्य योनिमस्तश्च विवः नमो विश्वतः परिहवामहे कवेभ्यः अस्माकमस्तु केवलः वे अन्यद्यजन्ते अन्यद्विषुरूपे हने द्यौरिवासी विश्वाहि मायावसि स्वधा वो भद्राते पूषण्यरातिरस्तु इन्द्राणि मासुनादिषु सुपत्नी महमश्रवम् इन्द्रमरुत्वयपायि सोमं यदाचार्यते अपि वसुतस्य तव प्रणीति तव सूरशर्मन्नाविवासन्ति कवयस्य यज्ञाः तदास्तु निरग्निर्भिस्करच्छन्नस्तप सूर्यः संवातो वात्वरपा अपश्रितः यमाय सोमगुं सुनुत यमाय जूताहविः यमगुं यज्ञो गच्छत्यग्निदूतो अलङ्कृतः प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जोमस्तर्नो अस्तु वैगस्याव पृथ्वीनैनाम् दूती सदा वृतस्तका कयाशचिष्टया वृता आयंगो पुष्णिरक्रमी सन्मातरं पुनः पितरं च पयन्सुवः नमोऽस्तु एके च पृथिवीमनो ये अंतरिक्षे ये दिवते सर्पेभ्यो नमः समुषद्भिरजायताः चतुर्क्षत्रं वयुधा चन्द्रं रयिं पूर्वीनं ब्रुवन्तं चन्द्रचन्द्राविर्जुन्ते योस्वा विवानां पदविकवीनां ऋषिप्राणां महिषो मृगाणां सेनो रुद्रा नागस्वति तिर्वणा नागं सोम पवित्रमत्येतिरेवन् मंगलाय बुधाय च श्री विद्यां परिपूर्णमेरु शिखरे